Ramayana, Srimad Ramayanasya, Srimad Ramayanasya, Sri Valmiki Ramayanasya, Balakande, Shashashtitamash Sargaha, Tasmin Sarge, Vyusha Shloka Hidanim, Tasya Vivaranam, Shlokasya, Kope, Asya, Atra, Shlokam Patitam Ichchati? Ichchati Kim Adya? पठामि महोदय अस्तु पठतु ततः परमकोपेन राजानो नृपपुङ्गव नरुधन्मिथलां सर्वे वीर्यसन्देहमागताः धन्यवादः अन्वयः भवति पुनः ततः परमकोपेन राजानो नृपपुङ्गव निरुन्धन् मिथिलां सर्वे वीर्यसन्देहमागताः अत्र पदच्छेदनं भवति ततः परमकोपेन राजानः नृपपुङ्गव इति सम्बोधनं निरुन्धन् मिथिलां सर्वे वीर्यसन्देहम् आगताः इति पदच्छेदनं सुलभमस्ति क्लिष्टानि पदानि न सन्ति अत्र क्लिष्ट सन्धया न सन्ति ततः परमकोपेन राजानः नरपुङ्गव नृपपुङ्गव निरुन्धन् मिथिलां सर्वे वीर्यसन्देहम् आगताः इति कः वदति जनकराजः वदति नृपपुङ्गव अभिप्रायं रामं प्रति वदति हे नृपपुङ्गव महाराज नृप अथवा भूमिपालेषु भूपालेषु श्रेष्ठ पुङ्गव इति पुङ्गव इति श्रेष्ठ इति अर्थः हे नृपेषु श्रेष्ठ ततः अनन्तरं ततः इत्युक्ते तस्मात् इत्युक्ते अनन्तरं राजानः परमकोपेन राजानः सर्वे राजानः राजानः पदस्य रूपं किमस्ति राजन् प्रथमाविभक्ति बहुवचनं राजानः सर्वे राजानः परमकोपेन अत्यन्तकोपेन परमकोपेन बहुकोपेन किम् अकुर्वन् अनन्तरमपि अस्ति अत्र राजानः पुनः इति प्रथमाविभक्तिः बहुवचनम् अस्ति अत्र सर्वे अपि प्रथमाविभक्ति बहुवचनम् अनन्तरं वीर्यसन्देहम् आगताः अत्रापि प्रथमा विभक्ति बहुवचनम् अस्ति सर्वे राजानः वीर्यसन्देहम् आगताः किम् आगताः वीर्यसन्देहम् आगताः वीर्यमित्युक्ते बलम् बलस्य विषये सन्देहम् आगताः आगता इत्युक्ते प्राप्ताः गति गच्छति इत्युक्ते प्राप्ति आगताः प्राप्ताः वीर्यसन्देहम् आगताः तेषां स्वात्मनाम् आत्मनां विषये बलस्य विषये सन्देहं संशयं प्राप्ताः इति इदानीं तेषां पराभवः अभवत् पूर्वं ते तोलनेऽपि असमर्थाः इदानीं कथम् अस्माभिः निराकृताः तस्य वीर्यसंशय अस्माकं बलम् अस्ति वा नास्ति अस्मे वयं तु सर्वे त्रिभुवनेषु त्रिलोकेषु प्रख्याताः महाबलवान् राजा महाराजः सर्वचक्रवर्ती अस्ति इत्यादि बहवः राजानः आगतः तत्र एकनिमिषम् सर्वे वीर्यं बलविषये बहवः राजानः प्रसिद्धाः त्रिषु लोकेषु परन्तु इदानीम् अस्माकं बलम् अस्ति कथं कुत्र आगच्छत् बलम् इदानीं सर्वसाधारणधनु एव दृश्यते
परन्तु तस्य तोलने अपि वयम् असमर्था इति बलविषये स्वस्य बलविषये तेषां सन्देहः प्राप्तः इति संशयः प्राप्तः सर्वे तदा परमकोपेन किम् अकुर्वन् मिथिलां निरुन्धन् मिथिलानगरीं निरुन्धन् निरुन्धन् इत्युक्ते किम् अत्र लङ्लकारे भूतकाले निरुन्धन् नी इति उपसर्गः प्लस् अरुन्धन् अरुन्धन् किं भवति कस्य समीपे अस्ति धातुकोशः रुद्धधातुं पश्यतु रूपाणि किं कानि सन्ति इति रूपाणि कथं भवन्ति रुद्धधातु धातुकोश रूपचन्द्रिका अस्ति कस्यचित् समीपे सकाशे पार्श्वे नास्ति अरुन्ध अहं मम समीपे अष्टाध्यायी अस्ति अत्र अष्टाध्यायी अनुवृत्ति अष्टाध्यायम् to be compassed, to agree, to approve. So, Arundhan, agree, ni Arundhan aham chintayami, disagree. Or, anya... Dhatma, Ashtadhyayana, dhatu kosha asti chet pashyatu, nasti chet asti. Rudha. Atra, rudha, rupachandraka asti chet pashyatu, rudha. तत्र रुध इत्युक्ते वयं सर्वे जानीमः रोधनम् अथवा विरोधः किं भवति विरोधः विरोध इति रुदुधातुं वैरिणं विरोध इति वयं जानीमः विरोधः किम् तस्य अर्थः कः विरोधः अपोजिशन् अपोजिशन् विरोध अत्र अपोजिशन् अब्स्ट्रक्षन् विरोध रोध अत्र रोधनं भवति गतिरोधनं तस्य अर्थ अस्माकं मार्गेषु सर्वत्र भवन्ति मध्ये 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 मार्गं तत्र गतिरोधनानि भवन्ति गतिरोधनमिति रूपचन्द्रिका मध्ये दोषः धातु नास्ति अस्ति महोदय रुधिर् रुधिर् पश्यतु रुधिर् रुधिर् इति धातु धातुपार्श्वे पठितः तस्य मूल मूलरूपं रुधिर् तस्य किं भवति तत् पश्यतु अनन्तु रोधनं विरोधः इत्युक्ते स्थगनम् इति अपोजिशन् अब्स्ट्रक्षन् तस्य रूपाणि भवन्ति लट्लकारे कस्मिन् गणे अस्ति एषः धातुः लट्लकाररूपं लट्लकाररूपं किं रोदति गणः कः भगिनि रुधादि एष एव प्रथमधातुः अयमेव प्रथमधातुः तत्र यथा भ्वादिगणे भू इति भू इति प्रथमधातुः अत्र रुधादिगणे रुध इति प्रथमधातुः रुधादि
दुधादिगणे सप्तमगणः किं भवति अत्र तस्य अस्य विशेषतः विशेषगणः अस्ति अत्र विशेषगणः विशेषगणः इत्युक्ते अस्य लट्लकाररूपं किं भवति महोदय लट्लकाररूपं किम् अस्ति पुस्तके रुन्धति न किं भवति पुस्तके किमस्ति अस्तु लट्लकाररूपं किम् ऋणद्धि इति विकरणप्रत्ययमध्ये रुद इति धातुः यथा युज् अस्ति युज् अपि अस्मिन् गणे एव युज् युञ्ज् युज् धातु युनक्ति युनक्ति तदपि एवमेव भिनत्ति छिनत्ति सर्वे ऋणद्धि ऋणद्धि रुन्धः रुन्धन्ति इति लट्लकाररूपाणि अस्तु लङ्लकाररूपाणि अत्र किम् अरुणत् अरुन्धाम् अरुन्धन् इति लट्लकाररूपं रुन्ध इति नीति उपसर्ग इति अरुन्धन् इति अस्य अर्थः कः भवति रोधनं कृतं निरोधनं कृतं निरोधनं प्रतिबन्धनम् तदेव निरुन्धन् इत्युक्ते प्रतिबन्धनम् अथवा निरोधनं कृतवन्तः सर्वे राजानः परमकोपेन यदा तेषाम् असामर्थ्यं प्रकटितं तदा चापस्य विषये असामर्थोलनविषये असामर्थ्यं प्रकटितं तदा सर्वे राजानः वीर्यसन्देहम् आगतः बलविषये सन्देहं संशयं प्राप्ताः मिथिलानगरीं किम् अकुर्वन् मिथिलानगरीं निरुन्धन् तत्र सर्वे तस्य आक्रमणं कृतवन्त इति निरुन्ध प्रतिबन्धनम् ओके यथा नगरस्य निरुन्धन् इत्युक्ते प्रतिबन्धनं कदा भवति यथा युद्धसमये कदा भवति पूर्वं कथम् आसीत् नगराणि एवं प्रायः एकस्मिन् प्रदेशे एव आसन् तस्य नगरस्य परितः नगरं परितः किं भवति स्म भित्तिः भवति स्म दुर्गः भित्तिः दुर्गः भित्तिः भवति स्म पूर्वं तस्य द्वारं भवति स्म महाद्वारम् अथवा अन्यानि द्वाराणि अपि भवन्ति स्म महाद्वारं भवति स्म तत्र महाद्वारमूलकं द्वारा तत्र जनाः यातायातं कुर्वन्ति स्म नगरस्य अन्तः बहिः परन्तु यदा युद्धं भवति तदा शत्रवः ऋतवः तस्य आक्रमणं कुर्वन्ति तदा किं भवति नगरं परितः अत्र दुर्गः अस्ति चेत् दुर्गं परितः सर्वे प्रतिबन्धनं कुर्वन्ति तदा किं भवति तदा मार्ग अतः कोऽपि अन्तः अपि न गन्तुं शक्नोति बहिः अपि न आगन्तुं शक्नोति प्रतिबन्धनं भवति तदा किं भवति तदा किञ्चित् कालात् तत्र जीवनं सुलभं नास्ति सुलभं न भवति किञ्चित् कालात् तत्र आहाराभावः भवति जलाभावः भवति तत्र जीवनं धान्यं तत्र अल्पं भवति अनन्तरं जीवनं सर्वम् अस्तव्यस्तं भवति तत्र अन्तः यातायात
विधानं कुर्वन्ति अस्तु इदानीं मुद्रणं समाप्य